ॐ श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभ्रुविजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र वैदिकी प्रक्रिया इत्याख्यं प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य तत्र तृतीयस्य अध्यायस्य अस्माकं क्रमे षष्ठः पाठः गतपाठः प्रवृत्तः अभूत्। अस्मिन् षष्ठे पाठे तत्र सर्वादौ अस्माभिः व्यत्ययो बहुलम् इति सूत्रे तत्र कालवाचिनः प्रत्ययस्य व्यत्ययस्य उदाहरणं दृष्टं। श्वः अग्निना आधास्यमानेन लुटः विषये अत्र लृट् प्रवृत्तः इत्युक्तं। ततः हलां व्यत्ययस्य उदाहरणं दृष्टं। तमसोगा अदुक्षत्, वस्तुतः प्रयोगस्तु अधुक्षत् इति भवति। तत्र धकारस्य दकारः भवति व्यत्ययेन। मित्रवयं सूरयः इति अग्रे अचां व्यत्ययविषये चर्चा कृता। मित्रावयमिति प्राप्ते, नाम तत्र मित्रा इति वस्तुतः भवेत्, परन्तु मित्रा इत्यत्र यः आ इति अस्ति तस्य आ इत्यस्य स्थाने अ इति भवति। स्वरव्यत्ययः यः कारिकायाम् उक्तः सः तु अग्रे वक्ष्यते इत्युक्तं। ततः प्रकृते कर्तृशब्दः कारकमात्रपरः भवति, तथा च तद्वाचिनां कृत्तद्धितानां व्यत्ययः, नाम कृत्तद्धितानां प्रत्ययानाम् अत्र व्यत्ययः भवति। अन्नादाय अण्विषये अत्र अच् भवति। यद्यपि अणि अचि च रूपे साम्यं स्यात्, परन्तु वेदे तत्र अवग्रहे विशेषो भवति इति पठितं। ततः च ञां व्यत्ययविषये पठितं। ञो यशब्दादारभ्य लिङ्या शिष्यङ् इति ञकारेण प्रत्याहारः, तेषां व्यत्ययः भेदति इत्यादिः उक्तः एव, नाम पूर्वम् उक्तः एव, सः विषयः स्पष्टीकृत एव इति। ततः अस्माभिः तत्र अग्रिमं सूत्रं पठितं, लिङ्या शिष्यङ् इति। आशीर्लिङि परे धातोः अङ् स्यात् छन्दसि इति सूत्रस्य उदाहरणं दृष्टं। वच उम्, एवं खलु। उम् इति आगमः भवति। मन्त्रं वोचेम अग्नये, वोचेम इति रूपं तत्र साधितं च। वार्तिकं पठितं। दृशे रग्वक्तव्यः अक् इति भवति। तत्र पितरञ्च दृशेयं मातरञ्च इति तत्र पठितं। ततः अङि तु, नाम अङ् यदि स्यात्, अक् यदि न स्यात्, तर्हि ऋदृशोङि गुणः इति गुणः प्रवर्तेत। दर्शेयं मातरम् इति किमपि अनिष्टं रूपं स्यात्। ततः अग्रिमं सूत्रम् अस्माभिः पठितं, छन्दस्युभयथा इति। तत्र तस्य अर्थः दृष्टः। धात्वधिकारे उक्तः प्रत्ययः सार्वधातुकार्धधातुकोभयसंज्ञः स्यात् इति। वर्धन्तु त्वा सुष्टुतयः इति तत्र उदाहरणं पठितं। वर्धयन्तु, नाम तत्र आर्धधातुकसंज्ञा अपि यदा प्रवृत्ता, ततः अणेरणिटि इत्यस्य प्रवृत्त्या तत्र नाम अस्य रूपस्य सिद्धिः जाता। नाम वर्धयन्तु इति वस्तुतः भवति, परन्तु वर्धन्तु इत्येव जातम् इति भावः। तत्र मूले अपि उक्तमेव, आर्धधातुकत्वान्निलोपः इति। ततः विषण्विरे सार्वधातुकत्वात् श्नुः श्रुभावश्च क्व विषण्विरे इत्यत्र। ततः परं तत्र हुष्णुवोः सार्वधातुके इत्यनेन यण अपि भवति, क्व विषण्विरे इत्यत्र। सार्वधातुकत्वं नाम सार्वधातुकसम्बद्धानि कार्याण्यपि उक्तानि, आर्धधातुकसम्बद्धानि कार्याण्यपि उक्तानि अभूवन्।
ततः पूर्वं पठितं सूत्रं तस्य सूत्रस्य उदाहरणानि अत्र उक्तानि। सूत्रमादौ स्मारितं, तस्य अर्थोऽपि अत्र निर्दिष्टः। आदृगमहानजनः किकिनौ लिट् च आदन्तात् ऋवर्णान्तात् गमादेश्च किकिनौ स्तः तौ च लिड्वत् इति सूत्रस्य उदाहरणं दृष्टं। बभ्रिर्वज्रं पपिः सोमं ददीर्घाः जग्मिर्युवा जग्निर्वृत्रमं जग्निर्वृत्रममित्रियं जज्ञिः इमानि उदाहरणानि साधितानि। ततः तत्र उक्तं लिड्वद्भावादेव सिद्धे ऋच्छितृताम् इति गुणबाधनार्थं कित्वं कस्य कि इत्येतस्य प्रत्ययस्य किन् इत्यस्य वा किनि तु नित्करणत्वात् स्वरे विशेषः भवति। ततः बहुलं छन्दसि इत्युक्तं ततुरिः जगुरिः अत्र उत्वविशेषः च स्मारितः। ततः अग्रे सूत्रम् अस्माभिः पठितं पठ्यमानं च वर्तते। तुमर्थे से सेन से असेन क्सेन कसे कसेन अद्धि अद्धिन् कद्धिः कद्धिन् शद्धिः शद्धिं तवै तवैं तवेनः इति। तुमर्थे धातोः वेदविषये गम्यमाने से सेन् इत्यादयः प्रत्ययाः भवन्ति इति सूत्रस्य अर्थः तत्र अस्माभिः दृष्टः। ततः परं तत्र क्रमशः उदाहरणानि दृष्टानि। से इत्यस्य क्षेरायः, सेन् इत्यस्य तावामेषे, असे इत्यस्य शरदो जीवसे, असेन् इत्यस्य जीवसे इत्येव भवति, नित्वात् आद्युदात्तः नाम स्वरे विशेषो भवति इति पठितं। ततः क्से इत्यस्य प्रेषे, कसेन् इत्यस्य गवामिव श्रियसे, अध्यै अध्यैन् इत्यनयोः द्वयोः उदाहरणं तत्र दृष्टं। जठरं प्रणध्यै इति। ततः पक्षे आद्युदात्तं नाम नित्करणत्वात् आद्युदात्तत्वमपि पक्षे भवति इति भावः। समीचीनम् इति एतावन्तः विषयाः अस्माभिः प्रकृते तत्र दृष्टाः। इदं सूत्रं पठ्यमानमस्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तुमर्थे 15 प्रत्ययाः भवन्ति। वक्षे इति वचः से कुत्वे षत्वं, कषसंयोगे क्षः एषे इति, इणो गुणः नकारो इङ् इत्यादिर्नित्यम् इत्याद्युदात्तार्थः प्रेषे इति। इणः से कित्वान्न गुणः, तत्र कित्वादुगुणः इति जातमस्ति, तत् परिष्कृतम् अपि आसीत्। आदुगुणः श्रियसे इयं नित्वात् आद्युदात्तः। इह मन्त्रे मध्योदात्तः पठ्यते, तत्र बाहुलकात् प्रत्ययस्वरो बोध्यः इति। गवामिव श्रियसे मध्योदात्तत्वम् अत्र पठ्यते इति। तत्र बाहुलकात् स्वरप्रवृत्तिः वक्तव्या इति च पठितमासीत्। इति एतावन्तः विषयाः गते पाठे अस्माकं क्रमे तत्र प्रवृत्ताः अभूवन्। इदानीं तुमर्थे से सेन से इत्यादि यत् सूत्रं वर्तते तदेव सूत्रम् अस्माभिः अग्रे पठनीयं वर्तते। तत्र कद्ध्यै कद्ध्यैन् इति नाम कद्ध्ये इति प्रत्ययतः आरभ्य अस्माभिः अग्रे पठनीयं वर्तते। आम्, तत्र अस्तु। कद्ध्यै कद्ध्यैन् नाम उदाहरणम् उच्यते इति भावः अस्य अवगन्तव्यः। आम्, ततः किम् उदाहृतमिति चेत् आहुवध्यै इति उदाहृतं वर्तते। आम्, तत्र सत्यं व्याख्यात्रा अपि उक्तं वर्तते। जुहोते रुवङ्
इति भवति। आङ् इति उपसर्गपूर्वकत्वात् प्रकृते हुदानादनयोः इति धातुः भवति। अस्मात् धातोः तुमर्थे सेसेन सेक्सेन इत्यादिना सूत्रेण कद्ध्यै अपि च कद्ध्यैन् इति प्रत्ययद्वयं भवति। एकः अनित् अपरः नित् वर्तते इति विशेषः। आहु अध्यै इति भवति। तदेव जुहोते रुवङ् इत्युक्तं खलु। केन सूत्रेण? अचिष्णुधातु भ्रुवाङ् योर्यङ्। अतः तत्र हु इत्यत्र यः उकारः तस्य उव् इति भवति। आह् उव् अध्यै आहुवध्यै। सम्यक् इति। पक्षे नित्स्वरः कः सः? आद्युदात्तः नित्वात् आद्युदात्तः इत्युक्तं खलु। अतः नित्स्वरः नाम आद्युदात्तस्वरः भवति इति भावः। नितमाश्रित्य प्रवर्तते यः सः। सम्यक्। ततः अग्रे प्रत्ययः उच्यते शध्यै। नाम शध्यै इति प्रत्ययस्य उदाहरणम् अधुना उच्यमानं वर्तते इति भावः। समीचीनम्। अतः तत्र व्याख्यात्रा तु किमपि न उच्यमानमस्ति खलु। मादयध्यै इति उदाहरणमस्ति। तत्र राधसः सः मादयध्यै इत्यस्ति। तर्हि प्रकृते मदीहर्षे इति धातुः भवति। णिजन्तात् अत्र अयं शध्यै इति प्रत्ययः भवति। अस्य अयं षित् वर्तते, अस्य अध्यै इति अवशिष्यते। तदेव व्याख्याता कथयति मदीहर्षे णन्तात् छध्यै प्रत्ययः तस्य भाववाचि सार्वधातुत्वात् सार्वधातुके यकि प्राप्ते व्यत्ययेन शप् गुणायादेशौ। नाम व्यत्ययं पुरस्कृत्य प्रकृते गुणः अपि च आयादेशः च गुणः आयादेशः च भवति इति भावः। ततः अग्रिमः प्रत्ययः भवति शध्यैन् इति। शध्यै इति अनित्, शध्यैन् इति नित् प्रत्ययः पठ्यमानः वर्तते। किमुदाहरणं व्याख्याता कथयति पिबध्यै इति। मूलं पश्यामश्चेत् वायवे पिबध्यै। सम्यक्। प्रकृते पा इति धातोः तुमर्थे सेसेन सेक्सेन इत्यादि सूत्रद्वारा शध्यैन् इति प्रत्ययः भवति। अयं षिदपि अस्ति निदपि अस्ति। अतः अध्यै इति अवशिष्यते। व्याख्याता कथयति अत्रापि यक् प्रसङ्गे व्यत्ययेन शप् यदा लब्धः तदा तु पाघ्रा इति पिबादेशः इति कथयति। अतः तत्र पिब अध्यै पिबध्यै इति सिद्धं भवति। पिब अध्यै इति जायते। तत्र अतो गुणे इत्यनेन पररूपमपि कर्तव्यं। पिबध्यै इति च भवति। सम्यक्। अग्रिमः प्रत्ययः भवति तवै। मूले दृश्यते खलु। तत्र उदाह्रियते दातवा उ इति इत्यस्ति। वस्तुतः प्रयोगः कः? दातवै। तत्र शाकल्यलोपव्यवस्थया प्रकृते दातवा उ इति दृश्यते। मूले तत्र दातवा उ इति दातवा एतदनन्तरं मम पुस्तके उ इति तत्र असंहितम् एव दृश्यते। तत्र संहिता नाम संहिता एव दृश्यते। असंहिता कर्तव्या। नाम स्पेस् यदुच्यते खलु दातवा उ इति। परन्तु पुरा प्राचीनमातृकासु एवं नाम लेखने तथा संहिता असंहिता न प्रदर्श्यते स्म। सः संहिता असंहिता इत्यपि उच्चारणस्य एव विषयः भवति स्म। उच्चारणं पुरस्कृत्य एव मातृकाभिः तत्र अवगम्यते स्म। नाम अत्र एवं संहिता असंहिता इति अस्ति। अतः तादृशः प्रभावः परवर्तिग्रन्थेषु अपि दृश्यते लेखनादिषु। अस्तु। परन्तु व्याख्यायां तु पश्यामः चेत् तत्र सम्यक् संहितां कृत्वा लिखितमस्ति दातवा उ इति। ततः तत्र इदम् उदाहरणं व्याख्याता कथयति ददातेः तवै अर्थात् तवै प्रत्ययः आयादेशः लोपः
दा तवै उ इति अस्ति खलु, लोपशाकलस्य यलोपः तावदेव। अतः दा तवा उ इति सिद्ध्यति। सम्यक्। अग्रे प्रत्ययः वर्तते तवेङ्। सम्यक्। सूतवे इत्यस्ति। ङित्वान् गुणः। धातुः कः? शून्यप्राणिप्रसवे। तुमर्थे शेषेण इत्यनेन तवेङ् इति प्रत्ययः भवति, सः ङित् भवति, अत एव ङित्वात् गुणः न भवति। अतः सूतवे सूतवे इति जायते। ततः अन्तिमः प्रत्ययः अस्ति तवेन् इति। नित् अस्ति। तवेङ् इति ङित् अस्ति, तवेन् इति नित् अस्ति। तस्य उदाहरणं दत्तं कर्तवे। कृञो गुणः कर्तुम् इत्यर्थः। सम्यक्। तर्हि वेदे अयं विशेषः। कृ तवेन् नकारः इति संज्ञां प्राप्नोति, नित्वात् आद्युदात्तस्वरः भवति, धातोः च गुणः भवति, कर्तवे कर्तवे इति रूपम् अत्र सिद्धं भवति। एतावान् विशेषः भवति अस्मिन् सूत्रे, तुमर्थे शेषेण से इत्यादि सूत्रे। सम्यक्। अधुना केचन शब्दाः अग्रिमसूत्रद्वारा तुमर्थे निपात्यमानाः वर्तन्ते। तदर्थम् अग्रिमं सूत्रम् अधुना पठामः। प्रयैरोहिष्यै अव्यथष्यै। सूत्रे त्रीणि पदानि वर्तन्ते। प्रयै इत्येकम् अव्ययं भवति इदं, रोहिष्यै इत्यपि अव्ययं भवति, अव्यथिष्यै इति चापि अव्ययमेव भवति। तत्र मूले उच्यते एते तुमर्थे निपात्यन्ते। नाम एते त्रयः शब्दाः अत्र वर्तन्ते ये तुमर्थे, एतेषां निपातनं प्रकृते क्रियते। तत्र क्व किं निपात्यते इति उच्यते। तत्र प्रयातुं रोढव्यं, प्रयातुं रोढुम् अव्यथितुम् इत्यर्थः। प्रयातुं रोढुम् अव्यथितुम् इति, नाम क्रमशः एते त्रयः अर्थाः त्रयाणामपि शब्दानाम् अत्र अवगन्तव्याः। प्रयै इत्यस्य प्रयातुं, रोहिष्यै इत्यस्य रोढुम्, अपि च अव्यथिष्यै इत्यस्य व्यथितुम् इति अर्थः अवगन्तव्यः। तर्हि प्रयै इत्यत्र किं किं निपातितं वर्तते इति चेत् कथयति व्याख्याता, प्रपूर्वाद्यातेः कै प्रत्ययः, या इति धातुः भवति खलु, तस्मात् कै तस्य ऐ इति अवशिष्यते। अतः प्रया ऐ इत्यवस्थायाम् आतो लोपीटि च इत्यनेन आ इत्यस्य लोपः भवति, प्रय ऐ प्रयै इति सिद्ध्यति। ततः रोहिष्यै इत्यस्ति। रुहेरिष्यै व्याख्याता कथयति। रुहेरिष्यै नाम रुह धातोः तत्र प्रत्ययः भवति इष्यै इति, रुह इष्यै। ततः लघुपदगुणे सति रोहिष्यै इति रूपं सिद्धं भवति। नै पूर्वात् व्यथेश्च इति कथयति अव्यथिष्यै इत्यस्य कृते, नाम नै पूर्वकत्वं भवति, न लोपो न इत्यनेन अ तस्य अवशिष्यते। अतः व्यथ धातोः नै पूर्वात् व्यथेश्च कः प्रत्ययः, तत्र इष्यै इत्येव प्रत्ययः अत्रापि वर्तते। अतः रूपं भवति तत्र अव्यथिष्यै इति। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रम् अधुना पठामः। सूत्रं भवति दृशे विख्ये च इत्यस्ति। सूत्रे दृशे इति विख्ये इति च पदद्वयम् अव्ययभूतमेव भवति। च इति अव्ययपदं भवति। तुमर्थे शेषेण से इत्यतः तुमर्थेत्यनुवर्तते, धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र अन्तर्भवन्ति। व्याख्याता कथयति योगविभागश्चिन्त्यप्रयोजनः, नाम
प्रयैरोहिष्यै अव्यथिष्यै दृशे विख्ये च इत्येवम् एकमेव सूत्रं खलु कर्तुं शक्यते स्म। दृशे विख्ये च इति सूत्रं किमर्थं कर्तव्यः, तस्य प्रयोजनं किं स्यात् इति कथयति अयम्। अग्रे कथयति दृशेः ख्यातेश्च के प्रत्ययः कित्वात् दृशेर्न गुणः, नाम के प्रत्ययः भवति इति शेषः अथवा स्यात् इति शेषः अत्र योजनीयः पङ्क्तौ। कित्वात् दृशेर्न गुणः, नाम अस्य कित्वात् दृश इति धातोः गुणः च न भवति इति भावः। सम्यक्। ततः ख्यातेरालोपश्च, ख्याधातोः यः आकारः वर्तते तस्य च आलोपः भवति। क्व विख्ये इत्यत्र इति भावः। तर्हि दृश् ए दृशे इति जायते, द्रष्टुम् इति अर्थः भवति। मूले उक्तः खलु अर्थः, द्रष्टुं विख्यातुम् इत्यर्थः। विख्ये इत्यस्य विख्यातुम्। अतः उभयत्रापि के प्रत्ययः अवगन्तव्यः भवति। एतावानेव विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रं पश्यामः। सूत्रं भवति शकीर्णं कमुलौ इति। तत्र शकी इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। णमुल् कमुलौ इति प्रथमान्तं, प्रथमाविभक्तेः द्विवचनान्तं भवति। तुमर्थे सेसेन से इत्यादि सूत्रात् तुमर्थ इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति शक्नोता उपपदे, नाम शक्नोतौ उपपदे तुमर्थे एतौ स्तः। स्थिपानिर्देशः व्याख्यात्रा ग्रन्थकारेण कृतः वर्तते। शक्नोतौ उपपदे तुमर्थे एतौ स्तः वेदे। कौ णमुल् कमुलौ, द्वौ प्रत्ययौ स्तः। णमुल् कमुल् इति। सम्यक्। उदाहरणं पश्यामः। प्रथमम् अस्ति विभाजं नाशकत् इति णमुलः उदाहरणमिति चिन्तयामि। अपलुपं नाशकत् इति कमुलः उदाहरणम् इति चिन्तयामि। तस्य मूले अर्थः अपि उक्तः वर्तते। विभक्तुम् अपलोप्तुम् इत्यर्थः। विभक्तुम् इति विभाजम् इत्यस्य अर्थः, अपलोप्तुम् इति अपलुपम् इत्यस्य च अर्थः भवति। पश्यामः व्याख्याता किं कथयति। विभाजमिति विपूर्वाद् भजते णमुल्, वि इति उपसर्गपूर्वकात् भज धातोः णमुल् इति प्रत्ययः प्रकृते भवति। णित्वात् अत उपधायाः इति वृद्धिः। अतः विभाजं मान्तम् इदम् अव्ययं कृन्मेजन्तः इत्यनेन अस्य अव्ययत्वं भवति। सम्यक्। ततः अपलुपम् इति लुप्लु छेदने इत्यस्ति धातुः। कित्वात् गुणाभावः, कित्वात् प्रकृते गुणः न भवति। अपलुपम् इति भवति। कित्वात् नाम कस्य, कमुल् इत्यस्य, एवं खलु। उभय नाम णमुलः कमुलः उभयोः अम् इत्येव अवशिष्यते, परन्तु एकः कित् अस्ति, गुणस्य बाधनाय सः च कित् कृतः वर्तते इति। एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति ईश्वरे। मूलं पश्यामश्चेत् ईश्वरे तोसुन् कसुनौ इति दृश्यते सूत्रम्। तत्र ईश्वरे इति सप्तम्यन्तं पदं भवति। तोसुन् कसुनौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति। तुमर्थे सेसेन सेसेन् क्सेन् इत्यादि सूत्रात् तुमर्थ इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्पद्यन्ते। सम्यक्। तत्र आम्, सूत्रार्थः उच्यमानः अस्ति व्याख्यात्रा। ईश्वरशब्दे उपपदे धातोः तोसुन् कसुनौ स्तः छन्दसि, एवं खलु। ईश्वरशब्दः उपपदभूतः अपेक्षितः, तदा तोसुन् अपि च कसुन् प्रत्ययः छन्दसि वेदे भवति इति भावः।
सम्यक् उदाहरणम् ईश्वरो विरचितोः इति वा न वा अयं प्रत्ययः अपि न एतौ प्रत्ययौ अपि तुमर्थे एव भवतः सापि स्पष्टता द्रष्टव्या तर्हि तोसुन् कसुनु तोसुनः इदम् उदाहरणं वर्तते तर्हि वि उपसर्गपूर्वकात् चर् धातोः तोसुन् इति प्रत्ययः भवति तोसुनः तोस् इति अवशिष्यते अतः विचर् तोस् इत्यवस्थायाम् इडागमः भवति विचर् इतोस् विचरितोस् सस्यरुत्वविसर्गे सति विचरितोः इति सिद्ध्यति तद् व्याख्याता कथयति चरगतौ इट् नाम इट् धातुः सः वर्तते इति भावः यदि तोसुनः उदाहरणम् इदानीं कसुनः उदाहरणं पश्यामः ईश्वरो विलिखः इत्यस्ति तत्र विपूर्वकात् लिख धातुः भवति तत्र ईश्वरे तोसुन् कसुनो इत्यनेन कसुन् प्रत्ययः भवति कसुनः ककारस्य इति संज्ञा भवति नकारस्यापि संज्ञा भवति उकारः उच्चारणार्थकः भवति अस् इत्येव अवशिष्यते अतः तत्र विलिख् अस् विलिखस् इति जायते ततः विभक्तिकार्यादिकं कृत्वा नाम अव्ययमिदं सम्पन्नं भवति अव्ययादाप्सुपः इत्यनेन सोर्लोपः भवति सस्यरुत्वविसर्गे सति विलिखः इति प्रयोगः तत्र सिद्धः भवति विचरितुं विलेखितुम् इत्यर्थः नाम विचरतोः इत्यस्य अर्थः कः विचरितुं नाम तुमर्थे एव एषा व्यवस्था वर्तते अपि च विलिखः इत्यस्य का व्यवस्था विलेखितुं क्षन्तव्य कः अर्थः विलेखितुम् इति अर्थः च भवति व्याख्याता किं कथयति पश्यामः विलिख इति लिख विलेखने इति धातुः भवति ततः कथयति कित्वान्न गुणः क्त्वातोसुन् कसुनः इति अव्ययत्वात् अव्ययादाप्सुपः इति विभक्तेर्लुक् नलुताङ्गस्य इति निषेधात् अत्वसन्तस्य च धातोः इति दीर्घो न इति स्पष्टता कृता अयं विशेषः अत्र भवति अग्रिमं सूत्रं पठामः व्याख्याता इङ्गितं करोति कृत्यार्थे मूले पश्यामश्चेत् कृत्यार्थे तवैकेन्यत्वनः इति दृश्यते तत्र सूत्रं सूत्रस्य पदपरिचयम् आदौ वयं प्राप्नुमः प्रथमं पदं भवति कृत्यार्थे सप्तमी विभक्तेः एकवचनमत्र भवति ततः तवैकेन्यत्वनः इति प्रथमाविभक्तेः बहुवचनान्तं भवति तवैश्च केञ्च केन्यश्च त्वञ्च तवैकेन्यत्वनः इति भवति छन्दसि लुङ्लङ् लिटः इत्यस्मात् सूत्रात् छन्दसि इत्यनुवर्तते तत्र मूले तु साक्षात् उदाहरणानि एव दृश्यन्ते सूत्रार्थः द्रष्टव्यः अस्ति व्याख्याता कथयति कृत्यानाम् अर्थः भावकर्मणि एवं खलु तयोरेव कृत्यक्तखलर्थाः इत्युक्तं खलु तयोरेव नाम कयोरेव नाम भावे कर्मणि च भावार्थे कर्मणार्थे एव च इति किं कथयति पुनः पठामि पङ्क्तिं कृत्यानाम् अर्थो भावकर्मणि तयोरेव कृत्यानां भावकर्मणोः विधानात् भावकर्मणो विधानसामर्थ्यात् इदमुच्यते तत्र एते प्रत्ययाः स्युः कृत्यार्थे तवैकेन्यत्वनः प्रत्ययाः भवन्ति इत्यर्थः भावे अथवा कर्मणि एव इति भावः अग्रे किं कथयति पश्यामः यद्यपि कृत्यानाम् अर्थः अर्थो भव्यगे प्रवचनीयो इत्यादि सूत्रं पठितं खलु पूर्वं भव्यगे इत्यादौ कर्तापि वह्यं स्नानीयम् इत्यादौ कारणादिरपि तथापि न तत्र कृत्यत्वेन कर्त्रादिषु विधानं किं तर्हि स्वरूपेण अग्रे कथयति कृत्यतया विधानं तु भावकर्मणोरेव इति भावः इति नाम भव्यगे इत्यादिषु यत्र
पित्रर्थे वह्यं स्नानम् इत्यादिषु करणार्थे च दृश्यते तत्रापि तत्र कृत्यत्वेन कर्त्रादिषु विधानं भवति न भवति इति कथयति। न तत्र कृत्यत्वेन कर्त्रादिषु विधानं न भवति, परन्तु स्वरूपेण भवति। किं तर्हि इति उक्तवान् खलु, किन्तु इति वक्तव्यं वा इति भाति पङ्क्तेः अर्थावगमाय अथवा पदानां मितसम्बन्धप्रकटनाय। कृत्यतया विधानं तु भावकर्मणोरेव इति भावः। कृत्यतया विधानं तु सर्वात्मनापि कृत्यानां भावकर्मणोः एव अर्थयोः भवति इति स्पष्टता कृता। अस्तु, अग्रे उदाहरणमस्ति। न म्लेच्छितवै इति भाष्ये कर्त्रा स्पर्शाह्निके अपि अयं प्रयोगः कृतः दृश्यते। वेदे तु भवत्येव। अस्माभिर्न म्लेच्छितवै इति वस्तुतः अध्याहर्तव्यम्। अस्माभिः इति नाम भावे प्रत्ययः अयं। तत्र म्लेच्छ इति धातुः अस्माभिः पूर्वं पठितः अस्ति एव। म्लेच्छ अव्यक्ते शब्दे व्याख्याता कथयति न म्लेच्छितव्यम् इत्यर्थः। अतः म्लेच्छ शब्दात् अयं तत्र तवै इति प्रत्ययः भवति। तस्य इडागमः म्लेच्छ इतवै मेलनेन म्लेच्छितवै सुप्रत्ययः तस्य हल्ङ्या नाम अव्ययादाप्सुपः इत्यनेन लोपे सति म्लेच्छितवै इति अवशिष्यते। सम्यक्। अवगाहे इति अस्ति खलु मूले। अवगाहे गाहु विलोडने इत्यस्ति। नाम अयं धातुः प्रकृते भवति। केन इति प्रत्ययस्य उदाहरणमस्ति एवं खलु। तत्र तवै केनः ए इति अवशिष्यते। ककारस्य इति संज्ञा अन्नकारस्यापि इति संज्ञा भवति। अतः अवगाह ए अवगाहे इति भवति। सम्यक्। अग्रिमः प्रत्ययः भवति तत्र केन्य। कः प्रत्ययः? केन्य। तस्य एन्य इति अवशिष्यते। किम् उदाहरणं? दिदृक्षेण्यः। कथयति? दृशेः सन्नन्तात् केन्यः अतो लोपः। नाम सन्नन्तात् अयं प्रयोगः भवति इति भावः। दिदृक्ष एन्य अतो लोपः, अकारस्य लोपः भवति। दिदृक्ष एन्य दिदृक्षेण्य अणत्वं भवति दिदृक्षेण्यः। एवं खलु इति। ततः अग्रे प्रत्ययः भवति त्वन्। तवैकेन्यत्वनः। तस्य रूपं तस्य उदाहरणमस्ति भूर्यस्पष्टकर्त्वं। भूर्यस्पष्टकर्त्वं। कर्त्वम् इति साधनं क्रियः त्वन् कथयति। डुक्रियकरणे इति धातुः कृ त्व धातोः गुणः कर्त्व। कर्त्व विभक्तिकार्ये कृते सति कर्त्वं कोऽर्थः? कृत्यम् इत्यर्थः। दिदृक्षेण्यः तत्र दिदृक्षितव्यः इति किमपि अर्थः तत्र वा द्रष्टव्यः। व्याख्याता कथयति यद्यपि तुमर्थे सेसेनसे इत्यनेन तुमर्थे तवै विहितः तथापि भावभिन्नेपि कर्मकारके तवै यथा स्यादित्येवमर्थं। नाम तदर्थमत्र पृथक् तवै इति प्रत्ययः पठितः वर्तते इति भावः। यतः सूत्रकारः वृथा न किञ्चिदपि पठति, सर्वमपि तत्र सार्थकं भवति। अग्रिमं सूत्रं पश्यामः। मूले अस्ति सूत्रं। व्याख्याता इङ्गितं करोति अवचक्षे इत्युक्त्वा। मूले पश्यामश्चेत् अवचक्षे च इति भवति सूत्रम्। ततः अवपूर्वात् चक्षिणः एष प्रत्ययः निपात्यते। अव इति उपसर्गपूर्वकात् चक्षिङ् इति धातुः वर्तते खलु व्यक्तायां वाचि। एष इति प्रत्ययः निपात्यते। क्व? अवचक्षे इत्यत्र इति भावः। शित्वात् सार्वधातुकत्वं तेन ख्यायादेशो न। तदर्थम् आर्धधातुकत्वम् अपेक्षितम् इति भावः। अतः अवचक्ष ए अवचक्षे एषः ए इति अवशिष्यते। अवचक्ष ए अवचक्षे न अवचक्षे सवर्णदीर्घाः नावचक्षे इति रूपं तत्र सिद्धं भवति। अयमस्ति अत्र विशेषः। ततः
अग्रिमं सूत्रम् अधुना पठामः। व्याख्याता इङ्गितं करोति भावलक्षणे। मूलं पश्यामश्चेत् तत्र सूत्रं दृश्यते भावलक्षणे स्थेण् क्रियवदिचरि हुतमिजनिभ्यस्तो सुन् इति। सम्यक् सूत्रस्य पदच्छेदः द्रष्टव्यः वर्तते। भावलक्षणे इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। ततः अग्रे स्थेण् क्रिय वदिचरि हुतमिजनिभ्यस्तो सुन् इति प्रथमाविभक्तेः एकवचनान्तं भवति। अत्र समाहारः नैव द्वितीयं पदम् एतावन्न भवति। द्वितीयं पदं भवति स्थेण् क्रिय वदिचरि हुतमिजनिभ्यः इति। अत्र इतरेतरयोगद्वन्द्वः वर्तते। प्रथमाविभक्तेः च बहुवचनं भवति। च इति अव्ययपदं भवति। कथं विग्रहः इति चेत् स्थाश्च इण् च क्रिय च वदिश्च चरिश्च हुश्च तमिश्च जनिश्च स्थेण् क्रिय वदिचरि हुतमिजनिभ्यः ते हुतमिजनयः तेभ्यः कृतमि स्थेण् क्रिय वदिचरि हुतमिजनिभ्यः तेभ्यः। एवम् इतरेतरयोगद्वन्द्वः अत्र अवगन्तव्यः। तोसुन् इति स्पष्टम् अस्ति एव। अपि च भावलक्षणे इत्यस्यापि अत्र विग्रहः ज्ञेयः। भावस्य लक्षणं भावलक्षणम् इति। समीचीनं। ततः अत्र स्था इण् क्रिय वदि चरि हु तमि जनि येषां धातूनाम् इतरेतरयोगद्वन्द्वः भवति। आम्, भावलक्षणे भावस्य नाम क्रियायाः लक्षणं भावलक्षणं। भावः क्रिया खलु भवति, अतः सा क्रिया प्रकृते विवक्षिता वर्तते। समीचीनं। ततः प्रकृतसूत्रं प्रति छन्दसि लुङ् लिटः इत्यतः छन्दसि इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। ततः सूत्रार्थः द्रष्टव्यः वर्तते। मूले तु सूत्रार्थः न चर्चितः। व्याख्याता कथयति कृत्यार्थे इति निवृत्तं। कृत्यार्थे इत्यस्य प्रकृते सम्बन्धः नास्ति। तुमर्थे इति वर्तते। प्रकृत्यर्थविशेषणं भावलक्षणग्रहणम्। अधुना तत्र सूत्रार्थं कथयति। भावः लक्ष्यते येन तस्मिन् अर्थे वर्तमानेभ्यः स्थादिभ्यः धातुभ्यः तुमर्थे तोसुन् स्यात् छन्दसि। तुमर्थे तोसुन् इति प्रत्ययः भवति वेदे इत्युच्यते। सम्यक्। कथयति संस्थानादीनाम् अवधित्वेन लक्षणं भावः इति। भावलक्षणम् अर्थात् क्रियायाः समाप्त्यर्थे यः धातुः प्रकृते वर्तते तादृशः धातुः एव अत्र परिगणितः ग्राह्यः। एवं खलु। आसमाप्तेः सीदन्ति इत्यर्थः कस्य आसंस्थातोः सीदन्ति तद्विषये उक्तमेतेन व्याख्याता संस्थानादीनाम् अवधित्वेन लक्षणं भावः। समाप्तिपर्यन्तं तिष्ठन्ति इति। ततः कथयति सम्पूर्वो हि तिष्ठति हि समाप्तौ रूढः। सम्पूर्वकात् यः स्थाधातुः वर्तते सः समाप्त्यर्थे रूढः भवति। सन्तिष्ठते पिण्डपितृयज्ञ इत्यादौ इति दर्शनात् तत्र उदाहरणमपि ददाति। तर्हि सम्पूर्वस्थाधातोः तोसुन् प्रत्ययः संस्थातोः इति अव्ययमत्र भवति। एवं खलु। स्था इण् अस्ति खलु अग्रिमः धातुः, तस्य
उदाहरणं दत्तं वर्तते उदेतोः। तर्हि अत्र इणधातोः उदपूर्वकात् इणधातुः भवति। उद् इ भावलक्षणे स्थेणक्रिया इत्यादि सूत्रद्वारा तोसुन् प्रत्ययः भवति। उद इ तोस्, उदि तोस्। प्रकृते सार्वधातुकार्धधातुकयोः इत्यनेन धातोः गुणः भवति। उद् एतोस्, उदेतोस्, सस्य ऋत्विविसर्गः सति उदेतोः। सुपः तु लुक् भवति, अव्ययादाप्सुपः इति तच्च न विस्मर्तव्यम्। अस्तु, ततः अग्रिमः धातुः भवति क्रिय इति धातुः। तस्य तत्र उदाहरणं दृश्यते अपकर्तोः इति। तत्र अप इति पूर्वकत्वात् कृ धातोः भावलक्षणे स्थेण्क्रियवतिचरीभूतमि जनिभ्यस्तोसुन् इत्यनेन तोसुन् इति प्रत्ययः भवति। अपकृ तोस् धातोः गुणः भवति। अपकर् तोस्, अपकर्तोस् सुप्रत्ययः हल्ङ्याजनलोपः सस्य ऋत्विविसर्गः सति अपकर्तोः इति रूपं सिद्धं भवति। कृ धातोः अनन्तरं धातुः भवति वद् धातुः। तत्र उदाहरणं दृश्यते प्रवदितोः। प्रकृतसूत्रेण तोसुन् प्रत्ययः प्रवद् तोसुन्, तोस् इडागमः भवति। प्रवद् इ तोस्, प्रवदितोस् सस्य ऋत्विविसर्गः सति प्रवदितोः। चरधातोः प्रचरितोः, प्रचर तोसुन् इडागमः भवति। प्रचरितोस् सस्य ऋत्विविसर्गः सति प्रचरितोः। प्रचरितोः एतदनन्तरं भवति होतोः। चरधातोः अनन्तरं होतोः तदेव धातुः परिगणितः खलु हु इति। अतः तस्मात् तोसुन् प्रत्ययः हु तोसुन्, तोसुनः तोस् इति अवशिष्यते। धातोः गुणः होतोस् सुप्रत्ययः तस्य अव्ययादाप्सुपः इत्यनेन लोपः सस्य ऋत्विविसर्गः सति होतोः इति प्रयोगः सिद्धः भवति। तमि इति अस्ति अग्रे। तमि जनिभ्यस्तोसुन् उपान्तिमः धातुः तमि। तस्य व्याख्याता कथयति तमुग्लानौ, नाम तमुग्लानौ इति धातुः प्रकृते भवति। तोसुन् प्रत्ययः तं तोसुन्, तं तोस्। प्रयोगः कः वर्तते आतमितोः इडागमः भवति। आतम् ईतोस्, आतमितोस् तदेव पूर्ववत् प्रक्रिया आतमितोः इति प्रयोगः भवति। ततः जन् इति अस्ति खलु, तस्य उदाहरणं दत्तं काममाविजनितोः सम्भवामः इति श्रुतिः इति कथयति। नाम वेदस्य वाक्यमेव आनीय अत्र ग्रन्थकारः उपस्थापितवान्। अतः इति श्रुतिः इति कथयति। नाम वेदे एवं रीत्या उदाहरणं दृश्यते। अतः आविजनितोः तर्हि प्रकृते तत्र आङ् अपि च वि इति उपसर्गद्वयपूर्वकात् जनधातोः तोसुन् इति प्रत्ययः इडागमः भवति। आविजन् इ तोस् आविजनितोस् सस्य ऋत्विविसर्गः सति आविजनितोः इति रूपं सिद्धं भवति। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमधुना पठामः। सूत्रं भवति एवं सृपितृदोः कसुन् इति। सृपितृदोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। सृपिश्च तद् च सृपि सृपिश्च तृद् च सृपि तृदौ तयोः सृपितृदोः एवं विग्रहः द्रष्टव्यः। भावलक्षणे नाम एतदस्ति खलु सूत्रं, पूर्वं सूत्रं पठितं भावलक्षणे स्थेण्क्रिय वदिचरि इत्यादि सूत्रात् भावलक्षण इत्यनुवर्तते। तुमर्थे सेसेन से इत्यतः तुमर्थे इत्यनुवर्तते। छन्दसि लुङ्लङ्लिटः इत्यतः छन्दसि इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। अतः एव कथयति किं मूले पश्यन्तु।
भावलक्षणे इत्येव। स च भावलक्षणः कः इति पूर्वं दृष्टमेव। भावलक्षणं नाम किम् इति विचारितमेव। व्याख्याता कथयति सृप्लुगतौ नाम सृपि इत्यनेन सृप्लुगतौ इति यः इकासूत्रे निर्दिष्टः वर्तते सः ग्राह्यः इत्यर्थः। ततः तृद् इत्यनेन उत्तृदिर् हिंसानादरयोः इति भावः इति धातुः ग्राह्यः। ततः कथयति भावलक्षणे अर्थे वर्तमानयोः सृपितृतोः तुमर्थे कसुन् नाम प्रत्ययः भवति इति भावः। मूले पुरा क्रूरस्य विसृपो विरप्शिन् विसृप इति उदाहरणं तत्र साधनीयं वर्तते। अतः कसुनः प्रकृते अस् इति अवशिष्यते। तर्हि वि सृप् अस् लघुपदगुणः वि सर्प अस् विसर्पस् सस्य ऋत्वविसर्गे सति तदेव सु प्रत्ययः भवति तस्य लोपः भवति विसर्पः इति रूपं भवति। क्षन्तव्यः विसृपः गुणः तु न भवत्येव यतः कसुन् इति कित् खलु अतः सः मया प्रमादः कृतः। गमनादित्यर्थः। गमनात् इति वा गन्तुम् इति वा यतः तत्र तुमर्थे इत्युक्तं खलु। परन्तु भावलक्षणविषयः अपि तत्र भवेत् तदपि अस्ति परन्तु तुमर्थे इत्युच्यते चेत् तर्हि तु गमनात् इति व्याख्यात्र यदुच्यते तस्य सङ्गतिः द्रष्टव्या अवगन्तव्यम् इतोपि। अस्तु तृद् धातोः उदाहरणं पुरा जतृभ्यः आतृतः आङ्गुसरपूर्वात् तृद् धातोः कसुन् प्रत्ययः आतृतः इति प्रयोगः सिद्धः भवति। इति तृतीयोऽध्यायः। एवञ्च अत्र अयं पाठः अपि सम्पन्नः भवति अयम् अध्यायोऽपि सम्पन्नः भवति। अखिलेपि तृतीयाध्याये वेदविषये यः विशेषः उक्तः सः विशेषः अस्माभिः अत्र पठितः। पाठम् अत्रैव उपसंहरामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च अस्माकं क्रमे वैदिकी प्रक्रिया इत्यस्य प्रकरणस्य तृतीयस्य अध्यायस्य सप्तमः अन्तिमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।